लिङ्गाष्टकं ब्रह्ममुरारिसुरार्चितलिङ्गं निर्मलभासितशोभितलिङ्गं जन्मजदुःखविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं देवमुनिप्रवराचितलिङ्गं कामदहनकरुणाकरलिङ्गम् रावणदर्पविनाशकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् सर्वसुगन्धसुलेपितलिङ्गं बुद्धिविवर्धनकारणलिङ्गं सिद्धसुरासुरवन्दितलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् कनकमहामणिभूषितलिङ्गं दक्ष सुयज्ञविनाशकलिङ्गं फणिपतिवेष्टितशोभितलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं कुङ्कुमचन्दनलेपितलिङ्गं पङ्कजहारसु सञ्चितपापविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गं देवगणार्चितसेवितलिङ्गं भावैर्भक्तिभिरेव च लिङ्गं दिनकरकोटिप्रभाकरलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् अष्टदलोपरिवेष्टितलिङ्गं सर्वसमोद्भवकारणलिङ्गम् अष्टदरिद्रविनाशकलिङ्गं तत्प्रणमामि सदाशिवलिङ्गम् सुरगुरुसुरवरपूजितलिङ्गं सुरवनपुष्पसदाक्षितलिङ्गम् परमपदं परमात्मकलिङ्गं तत्प्रणमामि सदा शिवलिङ्गम् लिङ्गाष्टकमिदं पुण्यं नः पटे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते बिल्वाष्टकं त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधम् त्रिजन्म त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणं त्रिशाखैः बिल्वपत्रैश्च अच्छिद्रैः कोमलै शुभे तव पूजां करिष्यामि एकबिल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम् शालाग्रामेषु विप्रेषु तटाके वनकूपयोः यज्ञकोटिसहस्राणाम् एकबिल्वं सिवार्पणं दन्तिकोटिसहस्रेषु अश्वमेधसतानि च कोटिकन्याप्रदानेन एकबिल्वं सिवार्पणम् एकञ्च बिल्वपत्रञ्च कोटियज्ञफलं लभेत् महादेवस्य पूजार्थम् एकबिल्वं शिवार्पणम् काशीक्षेत्रे निवासं च कालभैरवदर्शनं गया दृष्ट्या च एकबिल्वं शिवार्पणम् उमया सह देवेसं वाहनं नन्दिशङ्करं मुच्यते सर्वपापेभ्यो एकबिल्वं शिवार्पणम् इला बिल्वाष्टकं सम्पूर्णं शिवपञ्चाक्षरीस्तोत्रम् नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय मन्दाकिनीसलिलचन्दनचर्चिताय नन्दीश्वरप्रमदनादमहेश्वराय मन्दारमुख्यबहुपुष्पसुपूजिताय तस्मै मकाराय नमः शिवाय शिवाय गौरीवदनारविन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वर्षध्वजाय तस्मै सिकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमादि मुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय पञ्चाक्षरमिदं पुण्यं न्यः पटे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते अम्बिकानाथमङ्गलम् ॐ हरवो कैलासनिलया ॐ शिववो अम्बिकानाथमङ्गलम् ॐ हरवो कैलासनिलया ॐ शिवो